हरि ओम्। नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य 34तमं दिनम्। अत्र गतकक्ष्यायां वयं श्लोकद्वयं दृष्टवन्तः। अत्र त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भव। अत्र इत्युक्ते वयम् इदानीं कर्मयोगप्रकरणे वयं स्मः। तत्र इमे भागाः भवन्ति। प्रथमं कर्मयोगस्य महिमा उच्यते। ततः परं कर्मयोगस्य स्वरूपम् अग्रे उच्यते। तत्र महिमा 44तमश्लोकपर्यन्तं कर्मयोगस्य महिमा उक्तः। ततः परं श्लोकद्वयं कर्मयोगस्य स्वरूपं तत्र उच्यते श्लोकद्वयेन। ततः परं 50तमश्लोकादारभ्य प्रायशः 4 श्लोकाः। तत्र पुनः कर्मयोगस्य फलं तत्र उच्यते। अतः अत्र 3 भागाः सन्ति। महिमा, स्वरूपम् अथवा लक्षणम्, अनन्तरं कर्मयोगस्य फलम्। एवं तत्र क्रमः विद्यते। तत्र मध्ये कश्चन श्लोकः विद्यते, दूरेण ह्यवरं कर्म। तत्तु अर्जुनस्य उपदेशार्थं सः श्लोकः तत्र विद्यते। अत्र श्लोकमहिमा यदा उक्तः तदानीं तु तत्र विषयः कर्मयोगः विशिष्यते। तत्र किञ्चित् तत्र कर्मकाण्डस्य दूषणं कृत्वा तत्र महिमा उक्तः तत्र प्रथमं। तत्र पुनः गतकक्ष्यायां त्रैगुण्यविषयाः वेदाः, अतः त्वं निस्त्रैगुण्यः निर्द्वन्द्वः नित्यसत्त्वस्थः निर्योगक्षेमः आत्मवान् च भव इति तत्र उपदेशः कृतः। तत्र पुनः यदि अहं कर्माणि सर्वाणि अहं त्यजामि, कर्मकाण्डे उक्तानि कर्माणि यदि अहं त्यजामि, तर्हि तत्रत्य फलं मम न भवति खलु इति चेत् तथा नास्ति। अत्र यत् फलं तत्र लभ्यते तत् फलम् अत्र ज्ञानयोगमार्गे अथवा कर्मयोगे अपि तत् फलं लभ्यते एव। अतः फलं नष्टं भवति इति न चिन्तनीयम् इति तत्र उच्यते। पुनः अत्र यावानर्थोदपाने सर्वतः सम्प्लुतोदके इत्यनेन श्लोकेन। अस्तु, इदानीं किञ्चित् तत्र अहम् एतदपि वक्तुमिच्छामि। इत्युक्ते गतकक्ष्यायां निर्योगक्षेम इत्यस्य विवरणं चर्चा आगता। तत्र निर्योगक्षेमः इत्युक्ते प्राप्तस्य अप्राप्तिः, पुनः क्षम्यताम्, अप्राप्तस्य प्राप्तिः पुनः प्राप्तस्य रक्षणम् इति योगक्षेमः। निर्गतं योगक्षेमं यस्य सः निर्योगक्षेमः इति उच्यते। इत्युक्ते प्राप्तिः वा अथवा रक्षणं वा न करणीयम् इति तत्र भावः। परन्तु अत्र अर्जुन प्रसङ्गे कथं युज्यते इति चेत् तत्र वस्तुतः सः तेषां रक्षणं कर्तुम् इच्छति। वस्तुतः पूर्वं तेन सह सम्बन्धः प्राप्तः भीष्मेण द्रोणेन च, तस्य रक्षणं कर्तुम् अधुना इच्छति, तद् त्यक्तुं न इच्छति। अतः निर्योगक्षेम भव इति तत्र युज्यते इति एकम्। द्वितीयं, शास्त्रदृष्ट्या पश्यामश्चेत् अत्र निस्सङ्गः भव इत्येव तत्र वस्तुतः अर्थः। यदि निस्सङ्गः यदि भवामः तदानीम् अप्राप्तस्य प्राप्तौ इच्छा न भवति, तथैव प्राप्तस्य रक्षणे अपि इच्छा न भवति। अतः यदा निस्सङ्गः भव इति तत्र तात्पर्यं, सो बी डिटाच्ड्, सो तथा अर्थः भवति। तदेकम्। अनन्तरं तत्र निस्त्रैगुण्यः भव इत्यत्र निष्कामः भव इति व्याख्याने दृश्यते। तथैव तत्र निस्त्रैगुण्यो भव इत्यस्य अर्थः गुणातीतः भव इति तत्र अस्माभिः दृष्टम्। इत्युक्ते प्रथमं सत्त्वगुणाश्रितः भव, ततः परं निर्द्वन्द्वः भव, ततः परं निस्त्रैगुण्यः इत्युक्ते गुणातीतः भव इति तत्र दृष्टम्। तत्र सत्त्वस्थः इत्यत्र किम् उच्यते, यदि तमोगुणे वा रजोगुणे वा भवति, अभ्यासद्वारा तत्र सत्त्वगुणे भवितुं प्रयत्नः करणीयः इति तत्र तात्पर्यं। यावत् शक्यं तावत् तत्र सत्त्वगुणे प्रथमं भवितव्यम् इति तत्र तात्पर्यम्।
पुनः तत्र नित्यशब्दत्वात् तत्र प्रधानं तत्र वस्तुतः सत्त्वगुणप्रधानः सः भवेत् इति तत्र अर्थः। अत्र नित्यसत्त्वस्थः इत्यनेन सर्वदा 24/7 सत्त्वगुणे भवितुं न शक्यते। तदग्रे 13 अधिकारे अध्याये अस्माभिः पठ्यते। परन्तु अत्र यावत् शक्यं तावत् अधिकतया सत्त्वगुणे भवतु, अभ्यासद्वारा सत्त्वगुणे भव इति तत्र तात्पर्यम्। तथा भूत्वा पुनः निर्द्वन्द्वः भूत्वा ततः परं निस्त्रैगुण्यः भव इति अर्थः। अत्र निस्त्रैगुण्यः इत्यत्र गुणातीतः भव इति अर्थः। इदानीं किञ्चित् तत्र ज्ञास्यामः गुणातीतस्य लक्षणं किम्, अथवा अत्र कथं वयं वदामः अत्र गुणातीतः इत्युक्ते कः, एतद् वयं कथं जानीमः इति चेत् तत्र किञ्चित् चर्चां करिष्यामः। अत्र वस्तुतः वयं सर्वे अपि यथा विषयेषु सक्ताः वयं स्मः, तथैव वयं सर्वे अपि गुणेषु अपि सक्ताः एव. So we are all already associated or attached to the guna. So यदा गुणः कश्चन इदानीं तमोगुणः भवति चेत् इदानीम् अहं पठितुम् उपविशामि, तमोगुणः जायते, परन्तु पठितुं न शक्यते। अतः अस्मासु किं भवति, द्वेषः भवति। इदानीं पुनः यदि अहं निद्रां कर्तुम् इच्छामि परन्तु निद्रा एव न आगच्छति, रजोगुणस्य प्रभावः दृश्यते, तत्रापि द्वेषः दृश्यते। यदि अहं पठितुम् उपविशामि तदानीं सत्त्वगुणः प्रधानतया दृश्यते, तदानीं तत्र आसक्तिः भवति सत्त्वगुणे। सो एवं गुणेषु अपि सङ्गता दृश्यते। अतः सः अपि सङ्गः अस्माभिः त्यक्तव्यः। यः तमपि सङ्गं त्यजति सः गुणातीतः इति तत्र अग्रे उच्यते। एकवारं तदपि एकवारं पश्यामः। ओके, 14 अध्याये 22 पश्यामश्चेत् तत्र गुणातीतस्य लक्षणम् उच्यते। ततः पूर्वम् अर्जुनेन पृच्छ्यते अत्र कः गुणातीतः भवति, अत्र कैः लिङ्गैः वयं ज्ञातुं शक्नुमः एषः गुणातीतः इति। तथैव तस्य तादृशस्य गुणातीतस्य लक्षणम् अथवा आचारः कः भवति, एतद् अर्जुनस्य प्रश्नः। तत्र उत्तरं प्रथमश्लोकेन तत्र 22 सः वदति, सो प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति। अत्र वस्तुतः प्रकाशं च प्रवृत्तिम् अन्वयं पश्यामः चेत् प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव सम्प्रवृत्तानि निवृत्तानि वा न द्वेष्टि न काङ्क्षति। अत्र प्रकाशः इत्यनेन अत्र सत्त्वगुण उद्भवः, प्रवृत्तिः इत्यनेन रजोगुण उद्भवः, तथा मोहः इत्यनेन तमोगुण उद्भवः। अतः सत्त्वगुण प्रवृत्तौ अथवा निवृत्तौ तथा रजोगुण प्रवृत्तौ निवृत्तौ तथा तमोगुण प्रवृत्तौ निवृत्तौ च यः न द्वेष्टि न काङ्क्षति, यः तत्र रागं वा अथवा रागं वा द्वेषं वा न करोति सः गुणातीतः इति तत्र उच्यते। सो यत्किमपि यः कोऽपि भावः यः कोऽपि गुणः मयि भवतु, तत्र सर्वत्र अहं साक्षिरूपेण एव भवामि, तत्र मम रागः वा द्वेषः वा नास्ति इति तत्र गुणातीतस्य लक्षणम् उच्यते। अतः निस्त्रैगुण्यो भव इत्यत्र गुणातीतः भव, गुणातीतस्य लक्षणम् अत्र उच्यते। पुनः विस्तरेण वक्तव्यं चेत् कथम् उच्यते, अत्र पुनः श्लोकत्रयम् अग्रे भवति। सो उदासीनवत् सः गुणैः यः न विचाल्यते, one who is not disturbed with the gunas, somebody like udasinah. Udasina means one who neglects everything, one who doesn't care about anything. So how he actually behaves the similar way, one who is not attached or disturbed by any gunas, तथा भवति गुणातीतः। कीदृशभावः तस्मिन् वर्तते, गुणाः वर्तन्ते एव, so the always some guna will keep coming and going, like sattva guna can come and rajo guna can come and tamo guna can come and they keep changing.
So I don't pay attention to it. So udasinavat gunaihi yaha na vichalyate iti saha gunatitah. Punaha, these two are the basic lakshanams, and the swabhava or kimacharaha iti atra prishtam. So how does he behave? So tatra uttaram tu samadukha sukaha. Dukhe cha sukhe cha samaha. Punaha swastaha. Atra atmani stitaha. Samaloshtaashma kanchanaha. So loshte cha ashme cha kanchane sa samabhavaha yasya bhavati saha. Punaha priye api tulyaha अप्रिये अपि तुल्यः पुनः निन्दा स्तुत्योः अपि यः तुल्यः. So whether you praise or you just blame, he takes it equal. Whether इष्टतमं वा अनिष्टतमं वा तत्रापि समता, दुःखं वा सुखं वा तत्रापि समता. पुनः मृत्पिण्डस्य तथा काञ्चनयोः अभेदता. So तथा यः आचरति सः. पुनः मानापमानयोः तुल्यः. पुनः मित्रारिपक्षयोः अपि तुल्यः. अवगम्यते सरल संस्कृतमेव. पुनः सर्वारम्भ परित्यागी. सर्वस्य त्यागः येन क्रियते सः. सर्वारम्भ परित्यागी. One who completely give up, right? I don't get the right word. Okay, give up. So he is actually gunatitah. So saha uchyate gunatitah. तर्हि सः कीदृशं कार्यं करोति? So this is the actual work he generally does. सर्वकर्म परित्यागी नाम कः अर्थः? So देहधारण मात्र निमित्त व्यतिरेकेन सर्वकर्म परित्यागी इत्यर्थः. इत्युक्ते देहधारणार्थं यत् न्यूनातिन्यूनकर्म आवश्यकं तदेव कर्म तः आचरति. अन्यत् किमपि अधिकं न करोति. सर्वं यद्यत् प्रभवति तत्सर्वं सः साक्षिरूपेण स्थित्वा सर्वं पश्यति. तत्र तस्य मनः नैव गच्छति इति तत्र तात्पर्यम्. So this is the gunatita lakshanam. So this shloka is very important shloka. There are few shlokas in Bhagavad Gita very important. That is, out of them, this is one of them. Like prakasham cha pravrittim cha mohameva cha pandava na dveshti samvrittani na nivrittani kamshati. This is one of the important shlokas in Bhagavad Gita. And there is one more. Rajas tamas chabhibhuya sattvam bhavati bharata. Rajaha sattvam tamaschaiva tamaha sattvam rajastatha. So basically here is sattva guna comes when these two gunas go down, and similarly Rajoguna comes when Sattvam and Tama goes down, and the Tamoguna comes when Sattva and Rajas goes down. So the concept here is there is nobody who is purely with one particular guna. So all three gunas will be there all the time, but it keeps changing. So this is what it is. So this is the answer for Nitya Sattvastaha. How can one be a Nitya Sattvastaha? So no one can be 24/7 on Sattva because it keeps changing. But Sattva Pradhanaha iti vaktavayam tatra. So tatsya uttaram atra bhavati. So Nistraigunyaha tasya uttaram tu atra bhavati. 22nd this shloka. Basically, one who is able to objectify the mind, then for him it is easy to become the gunadita. So one who thinks or objectify his mind and what is happening in his mind, then for him it is easy to achieve the gunadita lakshanam. The that chapter again, this is again given here the same thing under Karma Yoga context. In the Karma Yoga context, Tattvavittu Mahabaho Gunakarma Vibhagayoho Gunaha Guneshu Vartante iti Matva na sajjate. So Tattvavittu Yaha Tattvam Janati Saha Kim Karoti Saha Vastutaha Gunana Vibhagam Saha Janati Gunakarmana Vibhagam Saha Samyak Janati Jnatva Kidrishi Bhavana Tasmin Bhavati. So Gunaha Guneshu Vartante iti Matva na Sajjate. So he doesn't get attached thinking that Gunaha Guneshu Vartante. Gunaha Guneshu Vartante nama the mind which is of three gunas. Generally three gunas will happen in mind: Sattva, Rajo, and Tamo.
and mind interacts with external objects, and objects also contain three gunas in nature. So the gunaha guneshu vartante, the mind which is interacting with the vishya both have the gunas in by nature, so that is how it behaves. So thinking that he doesn't get attached or engaged with those things, that means he is outside the mind. So tatha atra uchyate. Ataha, if you again go back to the second chapter, how do we connect it to second chapter? Atra Matra Sparshastu Kaunteya Shitoshna Sukha Dukkadaha Agamapayino Nityaha Tam Stitikshasva Bharata Yem hi na vyathayantyete Purusham Purusharshaba Samadukha Sukham Dhiram Somrututvaya Kalpate. So, till now we have seen in the second chapter, we have taken these shloka as the laukikam uddishya uktau imau shlokau iti evam asmabhihi patitam. So we have studied that this is for the life lesson, just how to behave in the loka. Basically, anatma drishtya katam pravartitavyam iti tatra uktam iti asmabhihi drishtam. But if you connect other shlokas, so when you say shitoshna sukha dukkadaha, and the sparsha and the sparshas are always the shitoshna sukha dukkadaha. The sparsha is nothing but this one. Gunaha guneshu vardante. So I think again there is a sparsha there. So it again talks about a gunadita lakshanam only here. And agama painaha. So they come and they go. So the guna, they keep changing and they come and go. Ataha tan stitikshasva. So you should just bear them. And yam hi na vyathayantyete, the one who is not affected by these things, saha mokshaya kalpate. He gets the moksha. And who is that person? Samadukha sukaha dhiraha saha. So this shloka generally interpreted as the anatma drishtya mau shloka iti uchyate. Parantu अत्र एतादृशम् आत्मदृष्ट्या अपि तद् स्वीकर्तुं शक्यते, अतः एव आत्मप्रकरणे अस्ति इति मम भावः. अतः अत्र निस्त्रैगुण्यो भव अर्जुना इत्यत्र you just be the sakshi for the manas and just observe what all things are happening in the manas. Don't get involved in the manakarma. So tadeva tatra uchyate. Atha nistraigunyaha nama, just be away and observe what is happening in the mana, and that is what we call it as gunadita iti. So tatra vaktavyamasi ataha atra aham yochitavan. Astu. I think there was a question last time, the gunadita lakshanam tu brahmanaha eva bhavati kalu katham purushasya bhavati iti, tatra idameva uttaram bhavati. Astu. Thank you all for watching this video. If you like this video, please comment and like and share this video. If you have any feedback or suggestions, please post them in the comment section below. Dhanyavadaha. Vayam punaha milishyamah.